अथैकविंशोऽध्यायः। मैत्रेय उवाच। मौक्तिकैः कुसुमस्रग्भिर्दुकूलैः स्वर्णतोरणैः महासुरभिर्धूपैर्मण्डितं तत्र तत्र वै चन्दनागुरुतोयार्द्ररथ्या चत्वरमार्गवत् पुष्पाक्षतफलैस्तोक्मैर्लाजैरर्चिर्भिरर्चितं सवृन्दैः कदलीस्तम्भैः पूगपोतैः परिष्कृतं तरुपल्लवमालाभिः सर्वतः समलङ्कृतं प्रजास्तं दीपबलिभिः सम्भृता शेषमङ्गलैः अभीयुर्मृष्टकन्याश्च मृष्टकुण्डलमण्डिताः शङ्खदुन्दुभिघोषेण ब्रह्मघोषेण चर्त्विजां विवेशभवनं वीरः स्तूयमानो गतस्मयः पूजितः पूजयामास तत्र तत्र महायशाः पौराञ्जानपदांस्तांस्तान् प्रीतः प्रियवरप्रदः स एव मादिन्यनवद्यचेष्टितः कर्माणि भूयांसि महान् महत्तमः कुर्वन् शशासावनिमण्डलं यशः स्फीतं निधायारुरुहे परं पदम्। सूत उवाच। तदादिराजस्य यशो विजृम्भितं गुणैरशेषैर्गुणवत्सभाजितं क्षत्ता महाभागवतः सदस्पते कौशारविं प्राह गृणन्तमर्चयन्। विदुर उवाच। सोऽभिषिक्तः पृथुर्विप्रैर्लब्धा शेषसुरार्हणः बिभ्रत्स वैष्णवं तेजो बाह्वोर्याभ्यां दुदोहगां कोन्वस्य कीर्तिं न शृणोत्यभिघ्नो यद्विक्रमोच्छिष्टमशेषभूपाः लोकाः सपाला उपजीवन्ति काममद्यापि तन्मे वद कर्मशुद्धम्। मैत्रेय उवाच। गङ्गायमुनयोर्नद्योरन्तराक्षेत्रमावसन् आरब्धानेव बुभुजे भोगान् पुण्यजिहासया सर्वत्रा स्खलिता देशः सप्तद्वीपैकदण्डधृक् अन्यत्र ब्राह्मणकुलादन्यत्राच्युतगोत्रतः एकदासीन्महासत्र दीक्षा तत्र दिवौकसां समाजो ब्रह्मर्षीणां च राजर्षीणां च सत्तमा तस्मिन्नर्हत्सु सर्वेषु स्वर्चितेषु यथार्हतः उत्थितः सदसो मध्ये ताराणामुडुराडिव प्रांशुः पीनायतभुजो गौरः कञ्जारुणेक्षणः सुनासः सुमुखः सौम्यः पीनांसः सुद्विजस्मितः व्यूढवक्षा बृहच्छ्रोणिर्वलिवल्गुदलोदरः आवर्तनाभिरोजस्वी काञ्चनोरुरुदग्रपात् सूक्ष्मवक्रासितस्निग्धमूर्धजः कम्बुकन्धरः महाधने दुकूलाग्र्ये परिधायोपवीय च व्यञ्जिताशेषगात्रश्रीर्नियमे न्यस्तभूषणः कृष्णाजिनधरः श्रीमान् कुशपाणिः कृतोचितः शिशिरस्निग्धताराक्षः समैक्षतसमन्ततः ऊचिवानिदमुर्वीशः सदः संहर्षयन्निव चारुचित्रपदं श्लक्ष्णं मृष्टं गूढमविक्लवं सर्वेषामुपकारार्थं तदा अनुवदन्निव। राजोवाच। सभ्याः शृणुत भद्रं वः साधवो य इहागताः सत्सु जिज्ञासुभिर्धर्ममावेद्यं स्वमनीषितम् अहं दण्डधरो राजा प्रजानामिह योजितः रक्षिता वृत्तिदः स्वेषु सेतुषु स्थापिता पृथक् तस्य मे तदनुष्ठानाद्यानाहुर्ब्रह्मवादिनः लोकाः स्युः कामसन्दोहा यस्य तुष्यति दिष्टदृक् य उद्धरेत् करं राजा प्रजाधर्मेष्वशिक्षयन् प्रजानां शमलं भुङ्क्ते भगं च स्वं जहाति सः तत्प्रजाभर्तृपिण्डार्थं स्वार्थमेवानसूयवः कुरुताधोक्षजधियस्तर्हि मेऽनुग्रहः कृतः यूयं तदनुमोदध्वं पितृदेवर्षयो मलाः कर्तुः शास्तुरनुज्ञातुस्तुल्यं यत्प्रेत्य तत्फलम् अस्ति यज्ञपतिर्नाम केषाञ्चिदर्हसत्तमाः इहामुत्र च लक्ष्यन्ते ज्योत्स्नावत्यः क्वचिद्भुवः मनोरुत्तानपादस्य ध्रुवस्यापि महीपतेः प्रियव्रतस्य राजर्षे रङ्गस्यास्मत्पितुः पितुः ईदृशानामथान्येषामजस्य च भवस्य च प्रह्लादस्य बलेश्चापि कृत्यमस्ति गदाभृता दौहित्रादीन्द्रुते मृत्योः शोच्यान् धर्मविमोहितान् वर्गस्वर्गापवर्गाणां प्रायेणैकात्म्यहेतुना यत्पादसेवाभिरुचिस्तपस्विनामशेषजन्मोपचितं मलं धियः सद्यः क्षिणोत्यन्वः मेधति सति यथा पदाङ्गुष्ठविनिसृता सरित्
विनिर्धुताशेषमनोमलः पुमानसङ्गविज्ञानविशेषवीर्यवान् यदङ्घ्रिमूले कृतकेतनः पुनः न संसृतिं क्लेशवहां प्रपद्यते तमेव यूयं भजतात्मवृत्तिभिर्मनोवचः कायगुणैः स्वकर्मभिः अमायिनः कामदुघाङ्घ्रिपङ्कजं यथाधिकारावसितार्थसिद्धयः असाविहानेकगुणो गुणोध्वरः पृथग्विधद्रव्यगुणक्रियोक्तिभिः सम्पद्यतेऽर्थाशयलिङ्गनामभिर्विशुद्धविज्ञानघनस्वरूपतः प्रधानकालाशयधर्मसङ्ग्रहे शरीर एष प्रतिपद्य चेतनां क्रियाफलत्वेन विभुर्विभाव्यते यथा नलो दारुषु तद्गुणात्मकः अहो ममामि वितरन्त्यनुग्रहं हरिं गुरुं यज्ञभुजामधीश्वरम् स्वधर्मयोगेन यजन्ति मामका निरन्तरं क्षोणितले दृढव्रताः मा जातु तेजः प्रभवेन्महर्दिभिस्तितिक्षया तपसा विद्यया च देदीप्यमाने जितदेवतानां कुले स्वयं राजकुलाद्विजानां ब्रह्मण्यदेवः पुरुषः पुरातनो नित्यं हरिर्यच्चरणाभिवन्दनात् अवापलक्ष्मीमनपायिनीं यशो जगत्पवित्रं च महत्तमाग्रणीः यत्सेवया शेषगुहाशयः स्वराड्विप्रप्रियस्तुष्यति काममीश्वरः तदेव तद्धर्मपरैर्विनीतैः सर्वात्मना ब्रह्मकुलं निषेव्यताम् पुमान् लभेतानतिवेलमात्मनः प्रसीदतोऽत्यन्तशमं स्वतः स्वयं यन्नित्यसम्बन्धनिषेवया ततः परं किमत्रास्ति मुखं हविर्भुजाम् अश्नात्यनन्तः खलु तत्त्वकोविदैः श्रद्धाहुतं यन्मुख इज्यनामभिः न वै तथा चेतनया बहिष्कृते हुताशने पारमहंस्य पर्यगुः यद्ब्रह्म नित्यं विरजं सनातनं श्रद्धा तपो मङ्गलमौनसंयमैः समाधिना बिभ्रतिहार्थदृष्टये यत्रेदमादर्श इवावभासते तेषामहं पादसरोजरेणुमार्यावहेयाधिकिरीटमायुः यं नित्यदा बिभ्रत आशु पापं नश्यत्यमुं सर्वगुणा भजन्ति गुणायनं शीलधनं कृतघ्नं वृद्धाश्रयं संवृणुतेऽनुसम्पदः प्रसीदतां ब्रह्मकुलं गवां च जनार्दनः सानुचरश्च मह्यम् मैत्रेय उवाच इति ब्रुवाणं नृपतिं पितृदेवद्विजातयः तुष्टुवुर्हृष्टमनसः साधुवादेन साधवः पुत्रेण जयते लोकानिति सत्यवती श्रुतिः ब्रह्मदण्डहतः पापो यद्वेनोत्यतरत्तमः हिरण्यकशिपुश्चापि भगवन्निन्दया तमः विविक्षुरत्यगात्सूनोः प्रह्लादस्यानुभावतः वीरवर्यपितः पृथ्व्याः समः सञ्जीव शाश्वतीः यस्येदृश्यच्युते भक्तिः सर्वलोकैकभर्तरी अहो वयं ह्यद्यपवित्रकीर्ते त्वयैव नाथेन मुकुन्दनाथाः य उत्तमश्लोकतमस्य विष्णोर्ब्रह्मण्यदेवस्य कथां व्यनक्ति नात्यद्भुतमिदं नाथ तवा जीव्यानुशासनं प्रजानुरागो महतां प्रकृतिः करुणात्मनाम् अद्य नस्तमसः पारस्त्वयोपासादितः प्रभो भ्राम्यतां नष्टदृष्टीनां कर्मभिर्दैवसंज्ञितैः नमो विवृद्धसत्त्वाय पुरुषाय महीयसे यो ब्रह्मक्षत्रमाविश्य बिभर्तीदं स्वतेजसा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे 21 अध्यायः।